वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वे ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम् गुरुरेव गति गुरुर्मेव भजे गुरुनैव सहास्मि नमो गुरवे न गुरोः परमं शिशिरस्मि गुरोः मतिरस्मि गुरो मम पाहि गुरोः। गुरुभ्यो नमः। अत्र द्रष्टुं शक्यते वा करपत्रम्? अस्तु। अत्र कोऽपि लिङ्क् विषये पृष्टवन्तः, प्रेषयितुं शक्नोति वा? वाट्साप् द्वारा प्रेषयतु कृपया। एकनिमिषम्। नमस्ते महोदय। नमस्कारः। प्रेषयिष्यसि महोदय? अस्तु। अत्र इतोपर्यन्तं तृतीय जुहोत्यादिगणपर्यन्तं दृष्टवन्तः खलु? इदानीम् अत्र चतुर्थगणः किम् अस्ति चेत् दिवादिगणीयः। दिवादिगणीयः अत्र दिव् इति अस्ति। दिवादिगणीय धातोः प्रत्ययं किम्? सर्वे जानन्ति एव। प्रथमवर्गे मया सूचितं खलु एतत् विषये। यकार भवति वा? उत्तमं। यकारः पूर्णतया किम् अस्ति? शन्।
उत्तमं पूर्णतया श्यन् अस्ति हा अत्र शकारः तु केन सूत्रेण इति भवति एतदपि जानन्ति एव लशक्व तद्धिते उत्तमम् उत्तमं लशक्व अतद्धिते इत्यनेन शकारः लोपः भवति अनन्तरं नकारः श्यन् इति अस्ति खलु नकारः केन सूत्रेण इति भवति सर्वदा हलन्त्यम् इत्यनेन इत् तस्य लोपः इत्यनेन लोपः उत्तमम् उत्तमम् इदानीं किं तिष्ठति अत्र य तिष्ठति या एव तिष्ठति इदानीं रूपं पश्येम अत्र दिव् इति धातु अत्र क्रीडा विजिगीष व्यवहारे द्युति स्तुति मोद मद स्वप्न कान्ति गतिषु अत्र एतत् बृहत् अस्ति दिव् इति अत्रैव अस्ति दिव् इति अत्र किम् अर्थे आगच्छति चेत् क्रीडा इति अर्थे आगच्छति दिव् दिव्यति क्रीडा क्रीडा इत्युक्ते किं गेम्स् एव खलु स्पोर्ट्स् लैक् दट् क्रीडा अनन्तरम् अत्र एतत् अत्र अस्ति वा इति पश्येम हलो भगिनी दिव् अर्थात् दिव्यति न वा दिव्यति एव तर्हि तत्र क्रीडा कुत्र अस्ति दिव्यति मध्ये न अत्र पश्यतु अत्र एतत् विषय आगच्छति क्रीडा विजिगीष अनन्तरं व्यवहारः द्युति स्तुति मोद मद स्वप्न कान्ति गतिषु इति अर्थे सर्वाणि अर्थानि अत्र भवन्ति एव अत्र द्रष्टुं न दिव् इति धातोः वा अत्र इदानीं पश्यतु अत्र द्रष्टुं न शक्यते खलु न एकनिमिषम् अर्थात् केवलं तत्र गणाः दृश्यन्ते एकनिमिषम् अत्र इदानीं अत्र दिव् इति अस्ति क्रीडा विजिगीष व्यवहारः इत्युक्ते जिगीषति वि उपसर्गपूर्वकेण अनन्तरं व्यवहारः एक्टिविटीस् द्युति अनन्तरं स्तुति मोद मुदु धातोः मोद मद स्वप्न कान्ति इति कान्ता लक्ष्म्याः पतिः तु कान्ता खलु कान्ति गतिषु इति अस्ति अत्र पश्यतु दिव अर्थमस्ति अत्र बहवः अर्थाः अत्र सन्ति एव एतत्तु परस्मैपदिनः अस्ति कति अस्ति धातवः कति स्तः जानन्ति एव वदतु न धातवः कति सन्ति 2000 अत्र मया अत्र परस्मैपदिनः आत्मनेपदिनः तावदेव अनन्तरम् अत्र उभयपदिनः अपि अस्ति खलु इदानीम् अत्र परस्मैपदिनः एव एतत् दिव् इति यत्र आत्मनेपदिनः नास्ति कुशलः भवति खलु किमर्थं चेत् अत्र आत्मनेपदिनः बहु क्लिष्टकरमस्ति अत्र परस्मैपदिनः इत्युक्ते सुलभतया भवति एव अत्र पश्यतु दिव्यम् अस्ति अत्र धातुः तु दिव्
परन्तु अत्र पश्यतु प्रथमपुरुष एकवचनं तु दीव्यति इति भवति। अत्र किञ्चित् क्रमः भवति इति वयं जानीमः। क्रमः इत्युक्ते प्रक्रिया। पूर्वतनवर्गे मया सूचितं खलु, तदेव अत्रापि भवति। दिव्य इत्युक्ते तादृश अर्थेषु भवन्ति एव, अर्थाः भवन्ति। दिवु इति भुवादिगणे धातवः। भू वा इति अस्ति, धातुः द्वयम् अत्र सन्ति। भू वा इति धातु आदिः, भुवादयो धातवः। अनन्तरम् एतत् भुवादिगणे दिव्यति इति ति एव, तीतः अन्ति इति अस्ति खलु, तीतः अन्ति। अत्र लट् अस्ति, वर्तमाने लट् इत्यर्थे। अनन्तरम् अत्र तिप् प्रयोगं कुर्मः। तिप् प्रयोगं तीतः अन्ति, सीतः त मीवहमः। अत्र अस्माकम् इच्छा प्रथमपुरुष एकवचनम् एव, प्रथमपुरुष एकवचनमेव। अतः ति इति स्वीकुर्मः। इदानीं दिवादिभ्यः शन् इति प्रत्ययम् अस्ति। एतत् प्रत्ययं स्वीकृत्य इदानीं मया उक्तं शन् अर्थं किं? शन् इति विकर्णप्रत्ययम्। विकर्णप्रत्ययम्, ओके। शन् इति पूर्वमेव वयं दृष्टवन्तः। एतत् सर्वं विकर्णप्रत्ययम्। अनन्तरं या एव तिष्ठति खलु, एतत्तु आकृति। अन्तिम आकृति किम् अस्ति चेत् या एव, अन्तिम आकृति। इदानीम् अत्र शकारः लशक्व अतद्धिते इत्यनेन इति भवति। नकारः तु हलन्त्यं तस्य लोपः इत्यनेन इति भवति। पूर्णतया या एव तिष्ठति। इदानीम् अत्र इत् इति वयं वदामः खलु, किञ्चित् कालानन्तरं 2 वर्षाणि 3 वर्षाणि 2 एतत् सर्वाणि गतवन्तः चेत् अत्र अनुबन्धलोपानन्तरम् इति वक्तव्यम्। अनुबन्धलोपानन्तरम्। इदानीं लशक्वततिते हलन्त्यं तस्य लोपः, एतत् सर्वाणि सूत्राणि सन्ति खलु। एतत् त्यक्त्वा किं वक्तव्यं चेत् अनुबन्धलोपानन्तरं किं वदेम? अनुबन्धलोपानन्तरं, किञ्चित् कालानन्तरम्। अस्तु, इदानीम् अत्र दिव् योगः श योगः न या योगः ति एव अस्ति। इदानीं हलीज इति एकं सूत्रम् आगत्य कार्यं करोति। एतत् सूत्रं किं करोति? ह्रस्वस्य दीर्घः भवति। ह्रस्वस्य दीर्घः भवति। सूत्रसङ्ख्या 8277। एतदपि पश्येम। द्रष्टुं शक्यते खलु? इदानीम् अत्र कोऽपि पठन्तु। अत्र एतदेव सर्वदा पठन्तु इति उक्तं चेत् अत्र स्थूलाक्षरैः यत् भवति एतदेव पठनीयम्। पठतु। अस्तु। रेफ वकारान्त धातोः उपधाभूतस्य इक् वर्णस्य हल् वर्णे परे दीर्घदेशः भवति। दीर्घादेशः। अत्र सन्धि जानन्ति वा? अत्र सन्धिः किं? सवर्णदीर्घसन्धि। सूत्रं न जानाति। अत्रैव अस्ति उत्तरम्। अकः सवर्णे दीर्घः। कुत्र? अत्र इदानीम् उक्तवती खलु सवर्णदीर्घः। अकः सवर्णे दीर्घः। एतत् पश्येम। इदानीम् एतत् मनसि स्थापयतु। रेप वकारान्त रेपः अस्ति चेत्, अनन्तरं वकारः अस्ति चेत्,
इदानीं दिव् स्वीकुर्मः चेत् अन्तिमवर्णः किम्? दिव् अन्तिमवर्णः किम्? वकार वकारः एव। आम् रेपः वकारान्त धातोः उपदा इत्युक्ते किम्? one previous to that last word. उत्तमम् उत्तमं। यत् अन्तिमवर्णः तिष्ठति तत् पूर्वं यत् वर्णः तिष्ठति एतदेव उपदा। अन्तिमवर्णस्य पूर्वं यत् वर्णः तिष्ठति तत् एव उपदा। इदानीम् उपदा भूतस्य इक् वर्णः दिव् इति अस्ति खलु। आम् अत्र वकारपूर्वं किम् अस्ति? दि दिव् पूर्वं दि अस्ति। दिव् ई अस्ति खलु। ई अस्ति। दकार एतत् इक् वर्णे अस्ति खलु। आम् अतः उपदायां तिष्ठति इक् वर्णस्य स्थाने हलि वर्ण परे अस्ति चेत्, अत्र हल् वर्णः परे किम् अस्ति चेत् अत्र दिव् य ति अस्ति। यकारः हल् वर्णः एव। अत्र प्रत्याहार वलि इति मया प्रेषितम्। एतत् प्रिण्ट् औट् अस्ति वा भवन्तः समीपे? न महोदय। अष्टाध्यायी.com न एतत् मया प्रेषितं प्रत्याहारवलि इति। एकनिमिषम्। खलु इदानीम् अत्र इक् वर्णः पश्यतु। इकार उकार ऋकार ऋकार एतत् इक् वर्णः। एतदेव प्रत्याहारवलि मया प्रेषितं ग्रूप् मध्ये। ओके अस्ति वा नास्ति वा? न जानाति। पश्यामः भगिनि। अहं प्रेषयिष्यामि पुनरपि। वयं लेखिष्यामः। आं महोदय। अस्तु, इदानीम् एतदेव प्रत्याहारः। इक् वर्णः तत्र तिष्ठति। इदानीं हल् वर्णे परे अस्ति चेत् इति अत्र दत्तं खलु। हल् वर्णे परे अस्ति चेत् इदानीं हल् कुत्र अस्ति इति पश्यतु। सर्वे सर्वाणि व्यञ्जनानि। हल् वर्णः महेशसूत्राणि अस्ति चेत् सर्वाणि व्यञ्जनानि हलन्त्येव। अतः तत्र परे अस्ति हल् वर्णः। हल् वर्णः परे अस्ति चेत् हल् वर्णः परे अस्ति चेत् उपदायां यत् वर्णः तिष्ठति तत् किं भवति? दीर्घः भवति। दीर्घः भवति। अतः एव अत्र दीव्यति इति भवति। पश्यतु अत्र, अतः एव दीव्यति। कुत्र भवति? एतत् चत्वारगणे भवति। चत्वारः गणः किम्? दिवादि। उत्तमं। दिवादिगणः धातुः। इदानीम् अत्र द्रष्टुं शक्यते वा? इदानीम् अत्र तदेव भवति। नश्यति, नृत्यति, कुप्यति, क्रुध्यति, तुष्यति, मन्यते। एतत् किं पदिनः इदानीम्? आत्मनेपदी। उत्तमम्। अनन्तरं विद्यते। अत्र विद् एकमेव अत्र दत्तं, परन्तु विद् चत्वारः भवन्ति। मनसि स्थापयतु।
अन्ते अग्रे एतत् सर्वाणि पदानि धातवः आगच्छति एव। इदानीम् अत्र आत्मनेपदिनः भवति। आत्मनेपदिनः एकं स्वीकृत्य पश्यामः। इदानीं विद्यते इति पश्यामः। विदज्ञाने बहवः अर्थविषये चत्वारः विद इति भवन्ति। एतत् विषये पश्येम। विद एतत्तु आत्मनेपदिनः। अत्र पश्यतु। द्रष्टुं न शक्यते खलु? एकनिमिषम्। इदानीं द्रष्टुं शक्यते वा? अत्र पश्यतु। विद अत्र चन्द्रबिन्दुः अस्ति चेत् चन्द्रबिन्दुः किं वक्तुं शक्यते? पूर्वरूपसन्धि न, अत्र विद इति अस्ति खलु? एतदेव अत्र मूलधातुः। एतदेव अत्र मूलधातुः। अत्र किं वक्तुं शक्यते चेत् विद इति भवति। विद इति अस्ति। विद अत्र चन्द्रबिन्दुः अन्ये नाम किम् अस्ति चेत् अनुनासिकवर्णः। मया पूर्वमेव उक्तं। कुत्रापि लिखन्तु। चन्द्रबिन्दुः अत्र लिखतु। इस् इक्वल् टु स्थापयतु अनुनासिकवर्णः। अत्र दकार उत्तरवर्ति किम् अस्ति? पूर्वं मया उक्तं लशक्व तद्धिते इत्यनेन शकारस्य इत् भवति। अत्र किं तिष्ठति? एव तिष्ठति खलु? लशक्व तद्धिते इत्यनेन शकार उत्तरवर्ति तिष्ठति। शकारः लशक्व तद्धिते इत्यनेन इत् भवति खलु? अत्र शकार उत्तरवर्ति अकार तिष्ठति। इदानीम् अत्र विद इति अस्ति। दकार उत्तरवर्ति किम् अस्ति? अनुनासिक अकार। उत्तमम्, अनुनासिक अकारः। अतः एतत् अनुनासिक अकारः। अनन्तरम् अत्र चन्द्रबिन्दुः एतत् मिलित्वा एव इत् भवति। केन सूत्रेण इत्युक्ते उपदेश अज अनुनासिक इत् इत्यनेन। एतत् न जानन्ति खलु? द्रष्टुं शक्यते वा? उपदेश अज अनुनासिक इत् इत्यनेन एव। अत्र सुशीला भगिनी पठतु। उपदेशे विद्यमानः अनुनासिकस्वरः संज्ञकः भवति। इत् संज्ञकः भवति। संज्ञा इत्युक्ते किम्? उत्तमम्। अत्र अनुनासिकवर्णः इत् भवति इति अत्र दत्तम्। अत्र पश्यतु। सु इति अस्ति। रामयोगः सु। रामयोगः सु। इदानीम् अत्र सु इति अस्ति। अस्मिन् प्रत्यये सकारात् परः अनुनासिक उकारः अस्ति। अतः अस्य उकारस्य इत् संज्ञा भवति। तदेव इदानीं किं दृष्टवन्तः? विद इति दृष्टवन्तः खलु? अत्र इदानीम् अत्र सु इत्यस्य उकार अनुनासिकवर्णः इत् भवति। इदानीं दिव इत्यस्य दकार उत्तरवर्ति अकारः अत्र अनुनासिक अकारः इत् भवति इति वक्तव्यं खलु? इदानीम् अत्र
दिवा इति केन सूत्रेण अकार दकार उत्तरवर्ति अकारः अनुनासिकवर्णः केन सूत्रेण इति भवति लशक उपदेशे उपदेशे जनुनासिक इत् अत्र कुत्रापि लिखतु अत्र चन्द्रबिन्दुः अनन्तरं दकारः स्थापयतु अनन्तरं सु इति अपि अस्ति एतदपि स्थापयतु देश अज उपदेश अज अनुनासिक इत् अस्तु मया अत्र ग्रुप् मध्ये प्रेषितम् इदानीम् अत्र द्विधातुः पश्येम अत्र पश्यतु द्रष्टुं शक्यते खलु द्विधातु अत्र विद्धातु विद ज्ञाने इति अर्थे आगच्छति विद सत्तायाम् इति अर्थे आगच्छति विद्लुरु लाभे इति अर्थे विद विचारणे विद चेतनाख्यान निवासेषु पञ्च वन एकं द्वे त्रीणि चत्वारि पञ्च अस्ति दिव इति अर्थे इदानीम् अत्र वयं शन् इति अस्ति खलु दिवादिगणीये एव अत्र किम् एतत् स्वीकुर्मः दिवादिगण एव खलु चत्वारः खलु दिवादिगण अत्र एव आत्मनेपदिनः अस्ति एतत् सर्वाणि विषयाणि अत्र अष्टाध्यायी.com मध्ये सन्ति एव विद दिवादिगणे पश्येम इदानीम् अत्र विद इति अस्ति एतत् विद अपि भुवादिगणे एव सन्ति अनन्तरम् एतत् अपि वर्तमाने लट् अस्ति अस्माकं आकाङ्क्षा किम् अस्ति विवक्षा किम् अस्ति तिप्तस्जि सिप्तस्त मिपुवस्मस् एतत् नास्ति किमर्थं चेत् एतत् तु आत्मनेपदिनः खलु अतः ता आतां ज इति तिप्तस्जि सिप्तस्त मिपुवस्मस् एतत् परस्मैपदी 3 4 78 पश्येम 3 4 78 अनन्तरम् अत्र किम् अस्ति पृथक्तया अत्र स्वीकरणीयं लकारस्य स्थाने तिप्तस्जि मिप्वस्मस् एतत् परस्मैपदिनः
अनन्तरम् अत्र त आतां झ ता सातां तादृशं भवति अत्र। अत्र पठितुं शक्यते वा? कोऽपि पठतु। आत्मनेपदिनः किं भवति? त आतां ज आस् आथां द्वम् इड् यः दहि वही महिड् महीन् इड् वहि वहि महीन्। वहि महीद् महिङ् एते हा। आदेशः भवन्ति। आदेशाः भवन्ति। एतत्तु आत्मनेपदिनः। त आतां झ उच्चारणस्थानं समीचीनतया मधुरमिव वक्तव्यं। कर्णे एतत् मधुरम् इव गन्तव्यं। त आतां प्रथमतकारः। अदने किमपि अत्र प्रयत्नं नास्ति एव। झ इति छ छ झ झ इति भवति। चत्वारः। अतः उच्चारणस्थानं समीचीनतया एतत्तु महाप्राणः अस्ति। अनन्तरं तास् एतत्तु महाप्राणः। तत् तास् गतवर्गे मया उक्तमेव। तास् आथां त्वम् इड् वहि महीम् एतत्तु आत्मनेपदिनः। इदानीम् अत्र किम् अस्ति इति पश्येम। अत्र पश्यतु, इदानीम् अत्र तिक्तस्जि एतत् नास्ति। किमर्थं चेत् एतत् परस्मैपदिनः। परस्मैपदे इदानीं त आतां ज इदानीम् अत्र ता एव अस्ति खलु। त आताम् अत्र त आताम् अत्र किं सन्धि भवति? इदानीमेव सवर्णदीर्घसन्धि। सवर्णदीर्घः सन्धि। अतः ताताम् इति न पठतु। त आताम् इति अस्ति। अतः प्रथमपुरुष विवक्षा अस्ति। अतः त एव तिष्ठति अत्र। विद् योगः ता इदानीं भवति। एतत् दिवादिगणीय धातुः खलु। पूर्वं वयं परस्मैपदिनः दृष्टवन्तः। इदानीम् आत्मनेपदी। अतः षण् तदेव भवति। किमर्थं? किमपि क्लेशः नास्ति एव। क्षमः नास्ति। अतः तत्र या एव तिष्ठति। लशक्व तद्धिते लशक्व अतद्धिते इत्यनेन शकारः इत् भवति। नकारः आलन्त्यं तस्य लोपः इत्यनेन भवति। अत्र या एव तिष्ठति। एतत्तु विकर्णप्रत्ययमस्ति। एतत् विकर्णप्रत्ययं किं बाधित्वा अत्र दिवादिभ्यः षण् इति भवति? किं बाधित्वा? मया बहुवारम् उक्तं। किम् अत्र बाधित्वा? उत्तमम्। का उक्तवती? अहम् इत्युक्ते अत्र कर्तरि शप् इति बाधित्वा। कर्तरि शप् सर्वत्र आयाति एव, परन्तु अत्र मया पूर्वं दृष्टवन्तः, वयं सूचितवन्तः। पुनरपि पश्येम वा? दिवादिभ्यः षण्। अत्र पश्यतु, कर्तरि शप् इति बाधित्वा। कर्तरि शप् बाधित्वा एव। द्वादिगणः, अदादिगणः, जुहोत्यादिगणः, दिवादिगणः। इदानीम् अत्र एतत् विषये गणपरिचयविषये एव वयं दृष्टवन्तः। अत्र पश्यतु, सर्वत्र कर्तरि शप् भवति एव, परन्तु अदादिगणे शप् लुकु भवति, पूर्णतया लुकु भवति। जुहोत्यादिगणे अपि लुकु भवति। जुहोत्यादिगणे किं भवति? श्लू भवति।
उत्तमं द्वित्वं भवति खलु द्वित्वं एतदेव मुख्यविषयम् अत्र द्वित्वं द्वित्वं इत्युक्ते डबल एकः वर्णः द्विवारम् आगच्छति भवति दिवादिगणीयः षण् किं बाधित्वा अत्र षण् आगच्छति कर्तरि शप् बाधित्वा एव अत्र षण् भवति स्वादिगणः अपि किं बाधित्वा स्नु भवति कर्तरि शप् तुदादिगणीयः तुदादिभ्यः श्यः कर्तरि शप् बाधित्वा श भवति रुदादिगणः कर्तरि शप् बाधित्वा स्नं भवति तरादिगण धातुः कर्तरि शप् बाधित्वा उ भवति क्रयादिगणः कर्तरि शप् बाधित्वा स्ना भवति चुरादिगणः निच् योगः शप् चुरादिगणे कर्तरि शप् आयाति एतत् मनसि स्थापयतु अत्र वेदमस्ति खलु वेदविषये यत् आयाति पुनरपि पुनरपि रटनं भवति पुनरपि अभ्यासं भवति तदेव एतत् सर्वाणि विषयाणि अभ्यासं करणीयमेव अत्र दिवादिगणे षण् किं बाधित्वा षण् आगच्छति कर्तरि शप् लिखन्तु कुत्रापि लिखन्तु कर्तरि शप् इति लिखतु इदानीम् अत्र दिवादिभ्यः षण् इत्यनेन यकार आगच्छति विद् योगः या योगः ते किमर्थमत्र विद् इति भवति विद विद् इति किमर्थम् आयाति न पूर्वम् अत्र विद इति अस्ति खलु दकार उत्तरवर्ति अकारः गच्छति अतः विद् एव तिष्ठति दकारः इद् एव तिष्ठति किमर्थं चेत् अकारः गच्छति अतः एव विद् तिष्ठति विद् योगः या योगः ते किमर्थम् अत्र ता ते इति भवति अत्र न आत्मनेपदिनः परन्तु आत्मनेपदिनः एतत् सूत्रं स्वीकृत्य एव ते इति भवति ते आत्मनेपदानां तेरे 3 4 79 पश्येम न दृश्यते महोदय अहं सूचयिष्यामि इदानीमेव मया अत्र क्लिक् कर्तम् इदानीं द्रष्टुं शक्यते वा किम् अस्ति पित आत्मनेपदानां तेरे इति भवति अत्र पश्य मृणालिनी पठतु पित आत्मनेपदानां तेरे टित् लकाराणां विषये आत्मनेपदस्य प्रत्ययस्य टी सम्यकस्य ए आदेशः भवति इदानीं टी इति संज्ञा कुत्र भवति चेत् आद्यन्तौ टकितौ न इदानीम् अत्र तकार उत्तरवर्ति किम् अस्ति अकार एतत् स्थाने एकारः भवति अतः एकारः भवति ते इति भवति तिते आत्मनेपदानां तेरे टी संज्ञकः टी इति ता उत्तरवर्ति आ एव टी अस्ति अत्र रा अन्य उदाहरणमपि दास्यामि राजन् इति अस्ति राजन् अत्र टी संज्ञकः किम् राजन् मध्ये नास्ति अन्ते इति वक्तव्यम् राजन् इति शब्दस्य अन्ते राजा आकार अन्ते हलन्त्यं नकारः अस्ति अनन्तरं
नकारः तदैव न भवति खलु। वर्णः अत्र किम् अस्ति पूर्णतया? राजा अस्ति खलु प्रथमपुरुषः। राजा राज्यम् अन् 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 एव टी संज्ञकः भवति। इदानीम् अत्र ठित आत्मनेपदानां टेरे इत्यनेन तकार उत्तरवर्ति अकारस्य स्थाने एकारः भवति। इदानीमेव सूत्रं दृष्टवन्तः खलु। टी संज्ञकस्य विषये टी संज्ञकविषये किं दृष्टवन्तः? तित् लकाराणां विषये तित् इत्युक्ते यत्र टी संज्ञकः भवति विषये आत्मनेपदस्य प्रत्ययम् अत्र ता एव अस्ति। प्रत्ययं तीतः अन्ति तदेव अत्र ता अर्थं ज भवति। अत्र प्रत्ययमेव खलु। तत्र प्रत्ययस्य अन्तिमवर्णस्य टी संज्ञकस्य अन्तिमवर्णः अत्र किम्? अकारः। उत्तमम्। अकारः एव अस्ति। अत्र अकारस्य स्थाने किम् आदेशः भवति? एकारः। अतः एव अत्र किं भवति इदानीं? विद्यते ते भूत्वा विद्याते विद्यते इति अन्तिमरूपं निष्पन्नम्। न सम्यक् अवगतं भगिनि। टी संज्ञकः इत्युक्ते अन्तिमवर्णः एव टी संज्ञकः। आं वा? कुत्रापि अन्तिमवर्णः टी संज्ञकः वा? कुत्रापि नास्ति। यत्र आत्मनेपदिनः आयाति तत् स्थाने एव टित आत्मनेपदानाम् अत्रैव उत्तरमस्ति। आत्मनेपदानाम् एव खलु। आतां मध्ये आता मध्ये आं भवति खलु। एकनिमिषं पश्येम। अहं चिन्तयामि अन्तिम हल् उपान्तिम हल् आरभ्य यत् सर्वम् अग्रे अस्ति तत् टित् अस्ति वा? आताम् इति पश्यतु अत्र। आताम् इति अस्ति खलु। अत्र अन्तिमवर्णः आम् अस्ति। आम् तर्हि तकार उत्तरवर्ति आम् यत् अस्ति टी संज्ञा स्थाने एकारः भूत्वा आते इति भवति। अत्र टी संज्ञकः अनन्तरं किम्? अनन्तरं किञ्चित् कार्यमपि अस्ति। बहवः सूत्राणि सन्ति। विद्येताम् एतत्तु लोट् लकारः। पूर्णतया एतत् द्रष्टुं किञ्चित् कालानन्तरं पश्येम। धातुरूपाणि आगच्छति एव किञ्चित् कालानन्तरम्। अत्र किं भवति चेत् पूर्णतया एतत् द्रष्टव्यमेव। विद्यते विद्येते विद्यन्ते विद्यसे विद्येते विद्यद्वे विद्ये विद्यामहे विद्यावहे विद्यामहे इति अस्ति। एतत् पूर्णतया किञ्चित् कालानन्तरं छात्राः एव अत्र वक्तव्यम्। विद्यते इति टिते आत्मनेपदानां टेरे इत्यनेन विद्यते इति भवति। अनन्तरं विद्येते इति भवति। अत्र किमर्थम् एतत् टिते आत्मनेपदानां टेरे इति अस्ति। अनन्तरम् अत्र आतोन्नितः इति एकं सूत्रम् आयाति। अनन्तरं लोपो व्योर्वलि इत्यनेन य आयाति। आद्गुणः इत्यनेन किमपि किञ्चित् कार्यं बहवः सन्ति। एतत् अग्रे पश्येम। इदानीम् अत्र दिवादिगणविषये किम् अस्ति इत्येव वयं दृष्टवन्तः। कुत्र गच्छति?
इदानीं द्रष्टुं शक्यते खलु दिवादिगणे दिवादिगणः परस्मैपदिनः दृष्टवन्तः आत्मनेपदिनः एकं स्वीकृत्य दृष्टवन्तः इदानीम् अत्र पञ्चमगणः किम् अस्ति अत्र पठतु कोऽपि पठतु स्वादिः पञ्चमः गणः सु इत्यादयः धातवः सुनोति इत्यादीनि क्रियापदानि इत्यादीनि क्रियापदानि अत्र पश्यतु विकरणप्रत्ययः इदानीं दृष्टवन्तः स्वादिगणे किम् अस्ति श्नु इति अस्ति इदानीम् अत्र शकारः केन सूत्रेण इति भवति लशक अतदिति नु एव तिष्ठति इदानीम् अत्र नु अस्ति खलु अत्र सार्वधातुक आर्धधातुकयोः इत्यनेन उकारस्य स्थाने ओकारः भवति उकारस्य स्थाने ओकारः अत्र उदाहरणरूपेण चिनोति इति स्वीकुर्मः एतत् सर्वाणि धातवः अत्र परस्मैपदिनः एव आप्नोति चिनोति शक्नोति दूनोति खलु अतः अत्र परस्मैपदिनः नास्ति एव आप्नोति आ इति अस्ति अस्तु एतदेव स्वीकुर्मः आप्नोति इति अस्ति प्रथमधातुः स्वादिगणीय धातुः खलु इदानीम् अत्र द्रष्टुं शक्यते वा इदानीं अत्र आप्नोति इति अस्ति धातुः तु आप्लुरु इति अस्ति एतदपि भ्वादिगणीय धातुः ऋकारः उत्तरवर्ती अनुनासिकवर्णः इति भवति केन सूत्रेण उत्तमम् उपदेशे अज अनुनासिक इत्येतेन इदानीम् अत्र आप् एव तिष्ठति एतदपि वर्तमाने लट् एव इदानीम् अत्र म्यूट् करोतु शब्दम् आगच्छति इदानीम् अत्र रेकार्डिङ्ग् कृतवन्तः खलु एतत् अत्रापि आगच्छति एतत् सौण्ड् ध्वनिः अत्र पश्यतु एतत् विवक्षा तिप् अस्ति अतः तिप् परस्मैपदिनः प्रथमपुरुष विवक्षा अस्ति इदानीम् आप् योगः श्नु अस्ति श्नु अत्र स्वादिभ्यः श्नुः इति भवति अत्र सार्वधातुक आर्धधातुकयोः इत्यनेन एव उकारस्य स्थाने ओकारः भवति अतः आप् योगः नो योगः ति वर्णमेलनेन किं भवति इदानीं यत्र प्रश्नः उदेति तत् स्थाने अन्म्यूट् करोतु अनन्तरं वदतु आप्नोति तावदेव एतत् गणः किम् आप्नोति भवती इदानीमेव पठितवती खलु पञ्चमगणः स्वादिगणः पञ्चमगणः एतत् समीचीनतया मनसि स्थापनीयं भुवादिगणः प्रथमगणः अदादिगणः द्वितीयगणः जुहोत्यादिगणः चतुर्थगणः स्वादिगणः पञ्चमगणः अनन्तरं किं तनादि तुदादिगणः षड् अस्ति अनन्तरं रुदादिगणः सप्तम अस्ति अनन्तरं तनादिगणः अष्टम अस्ति क्रयादिगणः नव भवति चुरादिगणः दश भवति तदेव मनसि स्थापनीयम् एतत् वाट्सप् मध्ये रेकार्ड् करोतु यत्र यत्र समयः अस्ति तत्र आन् करोतु अनन्तरं शृणोतु सावधानतया एतत् न आगच्छति रटनं सर्वदा भवितव्यमेव इदानीं नु इति अस्ति
नु इति केन सूत्रेण ओ भवति? उकारस्य स्थाने ओकारः भवति। अत्रैव उत्तरमस्ति खलु। सार्वधातुकार सार्वधातुकार्धधातुक। इदानीम् धातुकयोः अत्रापि सन्धिः किम्? सवर्णदीर्घसन्धि एव। सार्वधातुक धातुक आर्धधातुक। सार्वधातुक ककार उत्तरवर्ति अकारः तिष्ठति। अनन्तरम् आर्धधातुक अस्ति, अत्रापि अकारः अस्ति। अकार अकार मेलनेन आकारः भूत्वा सार्वधातुकार्धधातुकयोः एतत् सूत्रेण एव अत्र गुणः भवति। अतः एव आप्नोति इति अन्तिमरूपं निष्पन्नम्। स्वादिगणधातुः किं भवति? परस्मैपदिनः भवति। इदानीं दृष्टवन्तः खलु। इदानीम् अत्र षष्ठमगणः। सुशीला भगिनी पठतु। द्रष्टुं न शक्यते, एकनिमिषम्। पठतु इदानीं। सुदादिगणः षष्ठगणः सुद् इत्यादयः धातवः सुदति इत्यादीनि क्रियापदानि विकरणप्रत्यय च इष् अ श अ उदाहरणं मित् मिलति मिल् मिलति लिख् लिखति क्षिप् क्षिपति कृष् कृषति कृषति। अत्र एतत् सर्वाणि पदानि किम् अस्ति अत्र? परस्मैपदी। झटिति वक्तव्यं, तत्र किमपि आत्मनेपदिनः नास्ति, अतः तत्र तदेव भवति। मिलति अत्र अपि तिप् इति आगच्छति। अनन्तरम् अत्र शकारः इत्यस्य अकारः आगच्छति, अतः मिल इति भवति। ति योजनेन मिलति। लिखति लिक् योगः अयोजनेन लिखति। क्षिप् योगः आयोगः क्षिपति। कृषति अकारमेलनेन कृषति इति भवति, तकारमेलनेन। इदानीम् अत्र मृणालिनी पठतु, सप्तमगणः। रुधादिः सप्तमः गणः। रुद् इत्यादयः धातवः ऋणद्धि इत्यादीनि क्रियापदानि विकरणप्रत्ययः श्नं न अवशिष्यते। उदाहरणं छिद् छिनत्ति तृद् तृणत्ति भिद् भिनत्ति भुज् भुनक्ति भुङ्क्ते युज् युनक्ति। एतदपि किं गणीयः भवति? किं गणे? परस्मैपदिनः खलु। पदिनः परस्मैपदिनः। अत्र छिनति तृणति भिनति भुनक्ति अनन्तरं युनक्ति इति भवति। अत्र श्नं मध्ये किं तिष्ठति? न तिष्ठति। एतत्तु आकृति, अन्तिम आकृति न एव तिष्ठति। इदानीम् अत्र छिद् योगः न योगः छिनति एव, किमपि अत्र क्लेशः नास्ति। तृणति अत्र तृद् इति भवति। किमर्थम् अत्र नकारः आगच्छति इति? उत्तमं, नत्वम् आगच्छति। अट्कुपवाङ्नुम् इति अस्ति वा? अत्र रेपः अस्ति वा? ऋकारान्तः अस्ति अत्र। अत्र ऋकारान्तः पश्यामः।
द्रष्टुं शक्यते वा? हा इदानीम् अत्र तृणति इति भवति, तुतुतुत् धातुः। अत्र अपि तृद् इति अस्ति, तिप् इति प्रथमपुरुषविवक्षा अस्ति। इदानीं रुदादिभ्यः श्नम् इति अस्ति, एतत्तु मकारः अन्तिमवर्णः अस्ति। अतः मिदच्छोन्त्यात् परः एकं सूत्रमस्ति। अतः एव तृणद् नकारः मध्ये आगत्य तिष्ठति, अत्र आगत्य कार्यं करोति। एतत् पश्येम 3178 अत्र अस्ति वा इति नास्ति वर्तते। मिदचोन्त्यात् परः वा? आम्, अत्र तेन दत्तवन्तः। अस्ति अस्ति एव। अस्तु, इदानीं पश्यतु, अत्र अहं शेर् करोमि। इदानीं पश्यतु, रुदादिभ्यः श्नं सार्वधातुके कर्तरिप्रत्यये परे रुदादिगणस्य धातोः परः श्नं प्रत्ययः विद्यते। इदानीम् अत्र श्नं प्रत्ययः मध्ये अत्र पश्यतु, इदं गणविकरणं मित् अस्ति। मित् कुत्र भवति? श्नम् इति अस्ति खलु, अन्तिमवर्णः मकारः। अतः सूत्रं तत् मकारः स्वीकृत्य एकं सूत्रम् आगत्य कार्यं करोति। एतत् सूत्रस्य नाम किं? मिदोचोन्त्यात् परः। मिदचोन्त्यात् परः। एतत् सूत्रं किं वदति? धातोः अन्तिमस्वरात् अनन्तरम् आगच्छति, अन्तिमस्वरात् अनन्तरम् आगच्छति। अत्र धातोः अन्तिमस्वरात् परः वा? परः। अत्र पश्यतु, इदानीं अत्र अन्तिमस्वरं किम् अत्र अस्ति? तृ इति अस्ति खलु, स्वरः एव खलु। आम्, स्वरः एतत् वाक्यमस्ति स्वरः विषये। कोऽपि जानन्ति वा? स्वयं राजते स्वरः। स्वयं राजते। स्वयं राजते स्वरः। अत्र ऋ अस्ति, अ आ इ ई उ उ ऋ अस्ति खलु। एतत् स्वरः एव। अन्तिमस्वरात् अनन्तरं भवति, किं भवति? मिदोच्चोन्त्यात् परः। अत्र न दत्तं, परन्तु एतत् द्रष्टव्यमेव। प्रश्नः उदेति खलु, किमर्थम् अत्र नकारः मध्ये आगच्छति इति प्रश्नः उदेति खलु। अतः एव तत्र एकं सूत्रम् आगत्य कार्यं करोति। श्नम् इति प्रत्ययमस्ति, अन्तिमवर्णः मकारः अस्ति। एतत् मकारः श्रुत्वा एक सूत्रमपि आयाति, मिदोच्चोन्त्यात् परः इति। अन्तिम अच्वर्णात् परः एव नकारः तत्र आगत्य उपविशति। इदानीम् अत्र रेपः अस्ति खलु, अत्र तृ इति ऋकारः। अटकुप् वाङ् नुम् व्ययवायेपि इति सूत्रेण अत्र रेपः दृष्ट्वा एतत्तु दन्त्यनकारः, नारायणनकारः। एतत्तु मूर्धन्यनकारः, न महाप्राणनकारः। अतः दन्त्यनकारस्य स्थाने महाप्राणनकारः केन सूत्रेण आयाति? एतत् झटिति नागच्छति, एतत् मनसि स्थापयतु। अटकुप् वाङ् नुम् व्ययवायेपि बहुवारं वक्तव्यमेव एतत् सूत्रम्। नकार अस्ति खलु भगिनि, महाप्राण नास्ति न, नकार नत्वम् अस्ति खलु। नत्वमेव, परन्तु अत्र नतु महाप्राणः एव वक्तव्यं खलु। कथं महाप्राण? अनुनासिक पञ्चमवर्ण अस्ति न?
अनुनासिकपञ्चमवर्णः परन्तु अत्र पश्यतु अत्र तत्तु अल्पप्राण एव न खलु। तु अनुनासिकवर्णः एव पञ्चमवर्णः सर्वदा अनुनासिकवर्णः एव परन्तु अत्र प्रथम द्वितीय तथा सन्धि चतुर्थ महाप्राणः अस्ति। सन्धिपुस्तके पश्यतु अत्र कुत्र? दन्तेनकारस्य स्थाने महाप्राणनकारः आयाति इति वक्तव्यम् परन्तु उच्चारणं तु वयम् अल्पमेव कुर्मः। अनुनासिकवर्णः अपि वक्तुं शक्यते परन्तु अत्र एकनिमिषम् दन्तेनकारस्य स्थाने अत्र अनुनासिकवर्णकम् इतः पर्यन्तं वयं सर्वे अत्र महाप्राणः ख ख ख ग छ छ थ ड थ द प प श श सः एतत् ऊष्माणः वर्णाः इति दत्तं परन्तु अत्र वदामि एतत् प्रयत्नः अस्ति अत्र नासिकावर्णः नासिककण्ठादिवर्णः अनुनासिकवर्णः एव अन्तिमवर्णः सर्वाणि अस्ति खलु एतत् नासिका एव कण्ठादि एव अस्तु अत्र अनुनासिकवर्णः इति अस्तु वर्ग द्वितीय वर्ग चतुर्थ महाप्राण वर्ग प्रथम तृतीय पंचम आमाम् अत्र अनुनासिकवर्णः नकारः आयाति कार्यं करोति केन सूत्रेण कुत्र आयाति अनुनासिक तत्तु अट्कुप्वाङ्नुं व्यवायेपि इत्यनेन अत्र 842 एतदपि पश्येम एतत् पठतु कोऽपि शेर् करोमि शेर् करोमि अत्र पश्यतु पठतु कोऽपि पठतु रेफात् शकारात् परस्य नकारस्य नकारादेशः अट् वर्णस्य कवर्गीयवर्णस्य पवर्गीयवर्णस्य आङ् अस्य उपसर्गस्य अनुस्वारस्य च व्यवधाने अपि भवति व्यवधाने अपि भवति अस्तु अत्र पश्यतु अट्वर्णाः किं किम् अस्ति जानन्ति वा अट्वर्णाः इदानीम् अत्र प्रत्याहारवली मया अहं प्रेषयिष्यामि अत्र पश्यतु अनन्तरम् अत्र प्रिण्ट् औट् अपि करोतु मुद्रणं करोतु अट्वर्णस्य का वर्गीय वर्णाः कति सन्ति पञ्च अस्ति कक् गङ अनन्तरं पावर्गः अत्रापि पञ्च अनन्तरम् आङ् इत्युक्ते किम् उपसर्गम् अत्रैव उत्तरम् अस्ति अनन्तरम् अनुस्वारः जानन्ति खलु अनुस्वारः कुत्र भवति अनुस्वारः चत्वारः भवन्ति खलु एतत् नाम किम्
अनुस्वारः विसर्गः जिह्वामूल्यः उपत्मान्यः एतत् चत्वारः सन्ति खलु एतत् अत्र माहेश्वर किम् अस्ति पाणिनि पाठे न आगच्छति एतत् चत्वारः विषयाः नाम किम् सन्ति पुस्तके अस्ति एव अयोगवाहः उत्तमम् अयोगवाहः अत्र एतत् सर्वाणि कार्याणि भवन्ति अतः तत्र अटकुपवाङ्मनं व्ययवायपि इति सूत्रेण अत्र वयं सर्वे अत्र दन्ते नकारस्य स्थाने मूर्धन्य नकारः इत्येव वयम् उक्तवन्तः किम् अस्तु अनुनासिकवर्णः अपि अत्र वक्तुं शक्यते एव इदानीम् अत्र दन्ते नकारस्य स्थाने अनुनासिकवर्णः भूत्वा तृण इति भवति अनन्तरं दकारः एव अस्ति दकारः अनन्तरम् अत्र किमर्थम् अत्र तकारः भवति करि च इत्यनेन तृतीयवर्णस्य स्थाने प्रथमवर्णः आयाति एतदेव करि च इत्यनेन प्रथमतकारः भवति अनन्तरम् अन्ते अपि ति अस्ति खलु एतत् मिलित्वा अत्र तकारः द्वयं भवति अतः एव तृणति इति भवति तृणति इति भवति इति नास्ति तृणति किमर्थं चेत् अत्र तकारः द्वित्वं भवति द्विवारम् आयाति कार्यं करोति इदानीम् इतः पर्यन्तं यत् अभवत् किञ्चित् क्लेशः संशयः अस्ति चेत् अत्र लिखतु अग्रिमवर्गे पृच्छतु सर्वेभ्यः नमस्कारः अन्तिमश्लोकं कोऽपि वक्तुं शक्यते वा मङ्गलश्लोकम् वदतु सहना भवतु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ओम् सर्वेभ्यः नमस्कारः शुभरात्रिः धन्यवादः धन्यवादः महोदय धन्यवादः धन्यवादः